गुरुवन्दना। गुरुब्रह्मा गुरुविष्णु गुरुदेव महेश्वर, गुरुसाक्षात् परं ब्रह्म, तस्मै श्रीगुरुवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं, तप्तदं दर्शितं येन तस्मै श्रीगुरुवे नमः। अज्ञानतिमिरान्धस्य ज्ञानजनाशलाकला, चक्षुरुन्मिलितं येन तस्मै श्रीगुरुवे नमः। नमः अनाकार ब्रह्मम् अनादिमुक्तिकारण, घटमध्ये प्रसिद्धेन तस्मै श्रीगुरुवे नमः। चैतन्यं शाश्वतं शान्ति व्यामातीतं निरञ्जनं, नादबिन्दुकालातीतं तस्मै श्रीगुरुवे नमः। मन्त्रमूलं गुरुकार्यं पूजामूलं गुरुमूर्ति, ध्यानमूलं गुरुपादं मोक्षमूलं गुरुकृपा। मन्मथ श्रीजगन्नाथ मद्गुरु श्रीजगद्गुरु, मदात्मा सर्वभूतात्मा तस्मै श्रीगुरुवे नमः।